Cast is now starting. All attendees are in listen-only mode. नमस्सर्वेभ्यः अद्य चम्पूरामायणस्य बालकाण्डे षष्ठः वर्गः डिसेम्बर् मासस्य चतुर्थः दिनाङ्कः लक्ष्मीं तनोतु नितरामितरानपेक्षमङ्घ्रिद्वयं निगमशाखिशिखा प्रवालं हैरम्बमम्बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरन्नः वाल्मीकिना रामायणस्य रचना कथमभूत् इति दृष्टवन्तः रामायणं विरचय्य वाल्मीकिः चिन्तयति अस्य काव्यस्य पठने प्रसारे च अधिकारी कः इति एनं प्रबन्धं प्रयोक्तुं कस्समर्थः इति चिन्ताम् उपगतवती सति भगवति वाल्मीकौ उपागतौ मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ विविधनरेन्द्रलक्षणौ कुशीलवौ कुशलवनामधारिणौ कुशः लवः इति द्वौ चारणौ सर्वत्र गत्वा ये गाथां प्रसारयन्ति तादृशाः चारणाः द्वौ चारणौ वाल्मीकेः समीपमागतौ इति लवकुशयोः वर्णनं करोति भोजः मिलितपरस्परोपमौ परस्परम् अत्यन्तं सादृश्यं विद्यते अनयोः यमलत्वात् बहुश्रुतौ वेदान् सर्वाणि शास्त्राणि च अधीतवन्तौ अत एव विद्वांसौ बहुश्रुतशब्दस्य अधीतशास्त्रः विद्वान् इत्यर्थः तादृशौ श्रुतिमधुरस्वरान्वितौ अनन्तरं तयोः स्वरः कण्ठः अपि अत्यन्तं मधुरः आसीत् विचक्षणौ बुद्धिमन्तौ धीमन्तौ विविधनरेन्द्रलक्षणौ नरेन्द्रः चक्रवर्ती नृपः तस्य लक्षणानि लवकुशयोः देहे सर्वत्र दृश्यन्ते रामस्य पुत्रौ इत्यतः अतः विविधनरेन्द्रलक्षणौ कुशीलवौ कुशलवनामधारिणौ उपागतौ वाल्मीकेः समीपम् आगतौ एतौ मुनिः परिगृह्य स्वां कृतिम् अपाठयत् वाल्मीकिः तौ शिष्यत्वेन स्वीकृत्य सम्पूर्णं रामायणं पाठितवान् ततः तौ पुनरिदस्ततो गायमानौ दृष्ट्वा रामः प्रहृष्टमनाः स्वभवनम् आनीय भ्रातृभिः परिवृतः निजचरितं गातुम् अन्वयुङ्क्त लवकुशौ आदौ वाल्मीकेः आश्रमे रामायणस्य गानं कुरुतः ततः कोसलस्य भिन्नेषु नगरेषु भिन्नासु वीथीषु रामायणं गायन्तौ सञ्चरतः तौ दृष्ट्वा रामस्य सन्तोषः उत्पन्नः तयोः गानं श्रुत्वा तथैव पुत्रौ इति प्राकृतिकः कश्चित् स्नेहः तौ स्वभवनम् आनीय सर्वैः सभामध्ये रामः तस्य सर्वे भ्रातरः मन्त्रिणः सर्वे उपविष्टाः तदा रामायणं गातुं सूचयति रामः ततः लवकुशौ रामायणं गातुम् आरभेते छन्दोमयीनां निलयस्य वाचाम् अन्ते वसन्तौ मुनिपुङ्गवस्य एतौ कुमारौ रघुवीरवृत्तं यथाक्रमं गातुमुपाक्रमेताम् यथाक्रमं यथा वाल्मीकिना उपदिष्टं तेनैव क्रमेण रामायणं गातुं लवकुशौ आरभेते इत्येतावत्पर्यन्तं गतवर्गे अधीतम् इतः परं सर्वमपि तैः किं गीतम् इति रामायणस्य कथां आरभते कविः आदौ अयोध्यायाः वर्णनेन आरम्भः भवति मूलरामायणे अपि तथैव आदौ अयोध्यायाः वर्णनं ततः दशरथस्य तस्य अमात्याः तस्य देशः एवं सर्वं वर्णयित्वा पुत्रशोकाकुलः दशरथः इत्येवं कथा अग्रे सरति तत्र एकादशः श्लोकः चम्पूरामायणे अनुवक्तुं ये इच्छन्ति
प्रसन्ना मणिकर्णिका, यू हैव टू अनम्यूट. नमो नमः। अस्ति प्रशस्ता, अस्ति प्रशस्ता, अस्ति प्रशस्ता, जनलोचनानां, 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 आनन्दसन्दायिषु, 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 कोसलेषु, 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 आज्ञा समुत्सारित, आज्ञा समुत्सारित, आज्ञा समुत्सारित, दानवानां, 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 राज्ञामयोध्येति, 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 पुरीरघूणां, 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 अस्ति प्रशस्ता जनलोचनानां, अस्ति प्रशस्ता जनलोचनानां, अस्ति प्रशस्ता जनलोचनानां. तत्र अस्ति प्रशस्ता तिकार ति इत्यत्र गुरुत्वं भवति. अस्ति प्रशस्ता जनलोचनानां, अस्ति प्रशस्ता जनलोचनानां, अस्ति प्रशस्ता जनलोचनानां, आनन्दसन्दायिषु कोसलेषु, आनन्दसन्दायिषु कोसलेषु, आनन्दसन्दायिषु कोसलेषु, आज्ञासमुत्सारितदानवानां, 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 राज्ञामयोध्येति पुरीरघूणां, राज्ञामयोध्येति पुरीरधु पुरीरघूणां, राज्ञामयोध्येति पुरीरघूणां. सम्यक्. परच्छेदः अस्ति प्रशस्ता जनलोचनानां आनन्दसन्धायिषु कोसलेषु आज्ञासमुत्सारित दानवानां राज्ञाम् अयोध्येति अयोध्या इति राज्ञा इति एकं राज्ञाम् अयोध्या राज्ञाम् अयोध्या इति रघूणां. सम्यक्. अस्मिन् श्लोके कथारम्भः क्रियते लवकुशाभ्याम् अयोध्यायाः वर्णनेन. अस्ति प्रशस्ता जनलोचनानाम् आनन्दसन्दायिषु कोसलेषु आज्ञासमुत्सारितदानवानां राज्ञाम् अयोध्या इति पुरी रघूणाम् इति पदच्छेदः. अस्ति इति क्रियापदं विद्यते. किमस्ति? पुरी, काचित् नगरी विद्यते. किन्नाम्नि पुरी? अयोध्या इति पुरी. अयोध्या इति नाम पुर्याः. योद्धुम् अशक्या अयोध्या इत्युक्ते अत्यन्तं बलिष्ठः दुर्गः विद्यते तस्याः, येन कारणेन केऽपि शत्रवः तत्र नगरम् आक्रान्तुं न शक्नुवन्ति इति अन्वर्थनाम विद्यते नगर्याः. साक्षात् मनुना निर्मिता इयं नगरी अयोध्या इति. अयोध्या इति पुरी अस्ति. कीदृशी सा पुरी? प्रशस्ता, अत्यन्तं प्रख्याता. आर्यावर्ते सर्वत्र विख्याता पुरी अस्ति. कुत्र अस्ति सा पुरी? कोसलेषु, कोसल जनपदे अस्ति. उत्तरकोसलं विशिष्य उत्तरकोसलः इत्युच्यते. तन्नाम्नि जनपदे. एतत् ज्ञातव्यं. यदा देशविशेषस्य नाम उच्यते सामान्यतः बहुवचने एव भवति. कर्णाटकेषु, केरलेषु,
आन्ध्रेषु इत्येवं जनपदस्य नाम बहुवचने उपयोक्तव्यम् इति नियमः. अत एव कोसलेषु, कोसलः इति एकम् एव राज्यम् अथवा जनपदः, किन्तु बहुवचने प्रयोगः क्रियते. अतः कोसलनामकजनपदे अस्ति इयं नगरी. कीदृशेषु कोसलेषु? आनन्दसन्दायिषु, जनलोचनानाम् आनन्दसन्दायिषु. ये जनाः तत्र वसन्ति तेषां लोचनानां, नाम नेत्राणां, फार् द ऐस् आफ् द पीपल्, आनन्दसन्दायिषु. सो दट् विच् डिलैट्स् द ऐस् आफ् द पीपल्. कथं भवति नेत्रानन्दः, कदा भवति अस्माकं देशस्य दर्शने इत्युक्ते, यत्र सर्वत्र समृद्धिः दृश्यते. यदा वयमपि कुत्रापि प्रयाणं कुर्मः, तदा बहिः पश्यामः, कीदृशं देशं दृष्ट्वा मनसः आह्लादः भवति. यत्र सर्वत्र हरिद्वर्णं भवति, सर्वत्र समृद्धिः, सस्यादीनां समृद्धिः भवति, तादृशदेशं दृष्ट्वा आनन्दः जायते. एवं समृद्धः देशः इत्यर्थः. समस्तसमृद्धतया नेत्रानन्दं कुर्वन्ति कोसलाः, कोसलनामकः देशः. तत्र इयम् अयोध्या इति राजधानी विद्यते. केषाम् इयं पुरी इति चेत्, रघूणाम् इत्यस्ति. रघुः प्रसिद्धः राजा, तद्वंशे उत्पन्नानां राज्ञां, राज्ञां पुरी इत्युच्यते. राजा प्रजारञ्जनात्, यः प्रजाः रञ्जयति स एव राजा इति कथ्यते. अतः प्रजारञ्जकानां, रघुवंशोत्पन्नानां नृपाणाम् इयं पुरी, रघूणां राज्ञां पुरी. कीदृशाः ते रघवः? आज्ञासमुत्सारितदानवानाम्. आज्ञया इत्युक्ते स्वस्य आदेशेनैव समुत्सारिताः दानवाः. तैः गत्वा युद्धं कर्तव्यम् इत्यपि नास्ति, केवलं ते आदिशन्ति चेत् भीत्या सर्वे दानवाः अपि पलायनं कुर्वन्ति इत्यर्थः. आज्ञया, केवलम् आदेशेन, वचनेनैव समुत्सारिताः, दूरात् निरस्ताः. उत्सारणं नाम दूरात् गमनं, समुत्सारणम् अत्यन्तं दूरं पलायन्ते दानवाः, असुराः, येषां तादृशानां प्रचण्डशासनानाम्, अत्यन्तं पराक्रमिणः ते नृपाः, तादृशानां रघूणां पुरी इत्यर्थः. सो अस्ति प्रशस्ता, सो वेरि फेमस् पुरी, अ सिटि काल्ड् अयोध्या. सो वेर् इस् इट् लोकेटेड्? कोसलेषु, इन् द कोसल कण्ट्रि. जनलोचनानाम् आनन्दसन्दायिषु, which delights the eyes of all the people because of its prosperity. So Ayodhya is in the Kosala country and it is ruled by Raghunam Ragyam, by the kings of the Raghuvamsha, who are Agnya Samutsarita Danavanam, by whose mere order all the demons are driven away, not by their valor. It is just by order, just by their words, all the demons are driven away. Such powerful rulers of the Raghu dynasty are ruling over this city called Ayodhya. Tatranvayaha janalochananam anandasandayishu kosaleshu, atyantam samriddhe kosalanamni janapade, आज्ञासमुत्सारितदानवानां रघूणां राज्ञाम् अयोध्या इति प्रशस्ता पुरी अस्ति. सकलसम्पत्समृद्धे उत्तरकोसलजनपदे प्रचण्डशासनानां, प्रजारञ्जकाणां, रघुवंशस्य नृपाणाम् अयोध्या इति अन्वर्थनामिका प्रसिद्धा नगरी विद्यते इति श्लोके उच्यते. So in the Uttarakosala country, which is very prosperous, ruled over by the kings of Raghuvamsha, who are engaged in the welfare of the people
and are equally powerful to keep away all the evil forces. So there is a city called Ayodhya, which is famed for its fortress, which does not allow, which is impregnable, which cannot be attacked by any enemies. So such a famed city is present in the Kosala country. Asti prashasta janalochananam ananda sanda ishikosaleshu ajna samutsarita danamanam rajnam ayodhyeti puri raghunam. Asti asabhuvi iti dhatoho latlakare prathamapuruse ekavachanam. Asti staha santi rupani janalochananam. Jananam lochanani, janalochanani tesham iti shashti tatpurushaha. Lochanam nayanam netram ikshanam chakshurakshini iti amaraha. Nayanam netram ikshanam chakshuhu akshi lochanam etani sarvani paryaya padani. Ananda sandayishu, anandam sandadati. దదాతి దత్త దదతి బహువచనే అస్తి ఇత్యతః సందదతి ఉపపద సమాసః తాచ్ఛిల్యే నిని ఇతి ప్రత్యయః ఆనంద సందాయిన్ ఇతి నకారాంతః పుల్లింగః సప్తమీ విభక్తౌ ఏకవచనే సప్తమీ విభక్తౌ బహువచనే క్షమ్యతాం టంకణ దోషః సప్తమీ విభక్తౌ బహువచనే ఆనంద సందాయిషు కోసలేషు ఇతి ఇత్యపి సప్తమీ బహువచనం దేశ విశేషస్య సంజ్ఞా సర్వదా బహువచనాంత భవతి ఇతి నియమః అతః బహువచనం ప్రయుక్తం. ఆజ్ఞా సముత్సారిత దానమానాం ఆజ్ఞయా సముత్సారితాః ఆజ్ఞా సముత్సారితాః తృతీయ తత్పురుషః ఆజ్ఞా సముత్సారితాః దానవాః ఏషాం తే ఇతి బహువ్రీహి సమాసః తేషాం. రాజ్ఞాం రాజన్ శబ్దః నకారాంతః పుల్లింగః షష్ఠీ విభక్తౌ బహువచనం. రాజా రాట్ పార్థివ క్ష్మాభృత్ నృప భూప మహీక్షితః ఇతి అమరః. సో రాజా రాట్ పార్థివః క్ష్మాభృత్ నృపః భూపః మహీక్షిత్ ఇత్యేవం పర్యాయ పదాని. దర్ ఇస్ ఆల్సో అనదర్ యూస్ఫుల్ థింగ్ ఆఫ్ ద అమరకోశ. వన్ ఇస్ యూ విల్ గెట్ టు నో ద పర్యాయ పదస్ ఆఫ్ వన్ వర్డ్. సే దెర్ ఇస్ రాజన్, సో యూ హ్యావ్ సే లర్న్ 6 or 7 వర్డ్స్ ఫార్ దట్. దర్ ఇస్ ఆల్సో అనదర్ వెరీ ఇంట్రెస్టింగ్ థింగ్ ఆఫ్ అమరకోశ. ద థర్డ్ వర్గ ఇస్ కాల్డ్ ద నానార్థవర్గ. సంస్కృతే బహూని పదాని తాదృశాని సంతి యేషాం బహవః అర్థాః భవంతి. So they will have multiple meanings. So the Amara will also collect what are the different meanings for a particular word. For example, for Raja, he says, Raja mrugaanke kshatriye nrupe. Rajan iti shabdaha mrugaanke mrugaankaha nama chandraha. Chandrasyapi Raja rajan iti shabdasya prayogaha kriyate. Atayeva ishvarasya రాజమౌలిహి ఇత్యపి ఉచ్యతే. సహ చంద్రమౌలిహి సర్వే జానీమః, ఇంతు రాజమౌలిహి ఇత్యపి నామ విద్యతే తస్య. కుత్రాపి ప్రసిద్ధ కచిత్ కృతిః అస్తి శ్రీకాళహస్తీశ ఇతి, తత్ర రాజమౌలే ఇతి సంబోధనం. అతః రాజా ఇత్యుక్తే చంద్రః ఇత్యపి అర్థః. క్షత్రియః యః త్రాయతే ప్రజాః తాదృశస్య క్షత్రియస్యాపి రాజా ఇతి నామ క్రియతే. నృపః నృపః మహారాజః ఇత్యర్థస్తు జ్ఞాయతే ఏవ. ఏవం త్రిషు అర్థేషు రాజన్ శబ్దస్య ప్రయోగః కర్తుం శక్యః ఇతి ఇత్యపి అమరకోశే అస్తి. సో దట్ ఇస్ అనదర్ కైండ్ ఆఫ్ రెఫరెన్స్ దట్ ద అమర ప్రొవైడ్స్. సో ఫార్ వర్డ్స్ విచ్ హ్యావ్ ఎ మల్టిపుల్ మీనింగ్, ఇట్ విల్ కలెక్ట్ వాట్ ఆర్ ద డిఫరెంట్ సెన్సెస్ ఇన్ విచ్ ఇట్ కెన్ బి యూస్డ్. అస్తు రాజ్ఞాం అయోధ్య యోద్ధుం శక్యా యోధ్య. సో యోధ్య ఇస్ దట్ విచ్ క్యాన్ బి ఫాట్. యుధ్ ఇతి ధాతోః నియత్ ఇతి కృత్ ప్రత్యయః యోధ్య ఇతి భవతి. న యోధ్య అయోధ్య ఇతి నైన్య సమాసః. పురీ
इकारान्तस्त्रीलिङ्गः पूस्त्री पुरीनगर्यौ वा इत्यमरः पूः इत्यस्ति पुर् इति रेफान्तः स्त्रीलिङ्गशब्दः पूः पुरौ पुरः इति पुरीनगर्यौ पुरीनगरी इति द्वे द्वौ शब्दौ वा इत्युच्यते विकल्पेन स्त्रीलिङ्गे अर्थात् नपुंसकलिङ्गे अपि प्रयोगः अस्ति पुरं नगरम् इति नपुंसकलिङ्गे अपि प्रयोगः भवति पुरीनगरी इति स्त्रीलिङ्गे अपि भवति पूः इति तु स्त्रीलिङ्गे एव पुरी रघूणां रघुः इति एकवचनप्रयोगे सः राजा दिलीपस्य पुत्रः रघुः इत्यर्थः रघूणाम् इति बहुवचनप्रयोगेन तद्वंशजानाम् इत्यर्थः भवति अत्र कोऽपि प्रत्ययः नास्ति रघोः अपत्यं पुमान् राघवः इति भवति राघवः इत्युक्ते अपि तद्वंशजाताः इत्यर्थः भवति किन्तु केवलस्य रघुशब्दस्य बहुवचनप्रयोगेनापि सः अर्थः लक्षणया गम्यते अस्मिन् श्लोके इन्द्रवज्रवृत्तम् गतश्लोके दृष्टवन्तः छन्दोमयीनामित्यत्र इन्द्रवज्र उपेन्द्रवज्रयोः मिश्रणम् आसीत् अत्र तु सर्वेषु पादेषु इन्द्रवज्र इत्येव वृत्तं द्वादश अक्षराणि भवन्ति प्रतिपादं स्यादिन्द्रवज्र तभज जगौगः तभज I think this lakshana, yadi tau jagau jaha, gaha, should be the lakshana. Tau, ta, ta, ja and two gurus, that is the lakshana of Indravajra. Okay, I'll change this. Syad Indravajra, yadi tau jagau gaha. So, ta, ta, ja and two gurus, that is the lakshana of Indravajra. So, you have ta, ta, ja, 3 into 3 is 9 letters plus last two gurus. Okay, so it is one of the most popular 11-letter chandas. So if there is a chandas with 11 letters, it is most likely either Indravajra or the Upendravajra. Asti prashasta janalo chananam ananda sanda ishukosaleshu ajna samutsarita danamanam rajnam ayodheti purira ghunam. अग्रिमः श्लोकः यत्र दशरथस्य वर्णनं क्रियते शारदा भगिनी तामावसद्दशरथः दशरथः कामावसद्दशरथः सुरवन्दितेन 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 संक्रन्दनेन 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 विहितासनसंविभागः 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 वृन्दारकारिविजये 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 सुरलोकलब्ध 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 मन्दारमाल्य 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 मधुवासित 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 वासभूमिः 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 तामावसद्दशरथसुरवन्दितेन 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 संक्रन्दनेन विहितासनसंविभागः संक्रन्दनेन विहितासनसंविभागः संक्रन्दनेन विहितासनसंविभागः वृन्दारकारिविजये सुरलोकलब्ध
वृन्दारकारि विजये सुरलोकलब्ध वृन्दारकारि विजये सुरलोकलब्ध मन्दारमाल्यमधुवासितवासभूमिः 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 पदच्छेदः ताम् आवसत् दशरथः सुरवन्दितेन सङ्क्रन्दनेन विहितासनसंविभागः वृन्दारक अरिविजये सुरलोकलब्ध मन्दारमाल्य मधुवासित वासभूमिः सम्यक् सो ताम् आवसत् दशरथः सुरवन्दितेन सङ्क्रन्दनेन विहित आसनसंविभागः वृन्दारक अरिविजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः एकमेव पदं वस्तुतः पठने मिलित्वा पठनीयम् वृन्दारकारिविजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः आदौ सौकर्यार्थं तत्र छेदः क्रियते वस्तुतः एकमेव पदं सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः इति दशरथस्य वर्णनम् आवसत् अधिवसति स्म इत्यर्थः किम् आवसत् ताम् ताम् पूर्वस्मिन् श्लोके अयोध्यायाः वर्णनं कृतं ताम् अयोध्यानगरीम् आवसत् तत्र अयोध्यायां वसति स्म इत्यर्थः कः आवसत् दशरथः ताम् आवसत् दशरथः दशरथनामा राजा अजस्य पुत्रः रघोः वंशे जातः प्रसिद्धः दशरथनामकः राजा अयोध्याम् आवसत् कीदृशः सः दशरथः इत्यत्र वर्णनद्वयं क्रियते सुरवन्दितेन सङ्क्रन्दनेन विहितासनसंविभागः दशरथः वृन्दारकारिविजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः दशरथः विशेषणद्वयं दीयते दशरथस्य सुरवन्दितेन सङ्क्रन्दनेन विहितासनसंविभागः विहितासनसंविभागः विहितः आसनसंविभागः आसनं नाम सिंहासनं राज्ञः सिंहासनं तस्य विभागः नाम अर्धं पूर्वकाले राज्ञां मध्ये गौरवप्रदर्शनस्य इदम् अयम् एकः इदमेकं विधानमासीत् अर्धासनं दीयते इति इत्युक्ते सिंहासनं तु महाराजस्यैव तत्र यदि कश्चित् अत्यन्तं प्रशस्तः अत्यन्तं गौरवस्य पात्रं भवति तर्हि महाराजः स्वस्य आसने तस्मै अर्धभागं ददाति इति सम्प्रदायः सो दट् इस् वन् वे आफ् शोयिङ्ग् रेस्पेक्ट् फार् सम्बडि अण्ड् इट्स् नाट् ईज़ी ऐ मीन् इट् केनाट् बि जस्ट् सम्बडि सो सम्बडि हू डिसर्व्स् ए ह्यूज् रेस्पेक्ट् बै द किङ्ग् सो हू इस् ईक्वल् टु द किङ्ग् इत्यर्थः यदा राजा स्वस्य सिंहासने एव अर्धभागं ददाति तदा तेन समः राजतुल्यः इत्यर्थः अतः विहितासनसंविभागः एषः सिंहासने अर्धभागं प्राप्तवान् कस्य सिंहासने इति चेत् सङ्क्रन्दनेन विहितासनसंविभागः सङ्क्रन्दनः नाम इन्द्रः देवेन्द्रः देवेन्द्रस्य सिंहासने एव दशरथः अर्धभागं प्राप्तवान् आसीत् सो ही हू शेर्ड् द थ्रोन् आफ् इन्द्र कीदृशः इन्द्रः कीदृशः सुरवन्दितेन सङ्क्रन्दनेन विहितासनसंविभागः सर्वे सुराः इन्द्रं
पूजयन्ति, यतोहि तेषां राजा सः इन्द्रः स्वस्य गौरवं प्रदर्शयितुं दशरथाय अर्धमासनं ददाति चेत् कः अर्थः? सो दश आल् द गाड्स् दे बो डौन् टु इन्द्र बिकास् ही इस् देर् हेड्. सो इन्द्र हिम्सेल्फ् इस् गिविङ्ग् हिस् हाफ् thrown to Dasharatha means Dasharatha is as good as Indra. That is, he is also worshipped by all the gods. So, by parampara. So, Suravanditena Sankrandanena Vihitasana Samvibhagaha Sarvaihi Devaihi Pujitaha Yaha Devendraha Tena Ardham Asanam Yasmai Dattam Tadrishaha Dasharathaha Ayodhyam Avasat Indratulyaha Ityarthaha. पुनश्च कीदृशः वृन्दारकारि विजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः. वृन्दारकारि विजये, वृन्दारकाः नाम देवाः, वृन्दारकाणाम् अरयः अरिः नाम शत्रुः, देवानां शत्रवः नाम असुराः, तेषां विजये. दशरथः देवायन्द्रस्य साहाय्यं कर्तुं गच्छति स्म, न केवलं दशरथः, तस्य प्राग्वंशाः सर्वेपि नृपाः. अत एव आज्ञासमुत्सारितदानवानाम् इति पूर्वमेव उक्तं. रघुवंशस्य सर्वेपि नृपाः इन्द्रस्य सुहृद्भूताः. यदा यदा इन्द्रस्य कण्टकं भवति, असुराणाम् आक्रमणं भवति स्वर्गे, तदा एतेषां साहाय्यं सः पृच्छति स्म इत्यस्ति. अत एव दिलीपस्य विषये अपि उच्यते रघुवंशे. दिलीपः असुरैः सह योद्धुं स्वर्गलोकं गत्वा प्रत्यागमनसमये कामधेनोः नमस्कारं न कृतवान् इत्यतः तस्य सन्ततौ विघ्नः अभूदिति. रघुः तस्यापि अस्ति, अजः, दशरथः, सर्वेपि तद्वंशीयाः राजानः इन्द्रस्य मित्राणि, अर्थात् तस्य साहाय्यं कर्तुं समर्थाः, इन्द्रस्यैव साहाय्यं कर्तुं समर्थाः इति. एवं वृन्दारकारि विजये, यदा कदाचित् युद्धसमये सः गतवान्, तत्र सर्वे दानवाः असुराः पराजिताः, ततः वृन्दारकारि विजये सति इति सतिसप्तमी, असुराणां पराभवे जाते सुरलोकलब्ध, तदा अत्यन्तं सन्तोषेण सुरलोके, सुरलोकः सुराणां लोकः स्वर्गः, तत्र लब्धानि प्राप्तानि. कथं प्राप्यते? सन्तुष्टैः देवैः दत्तानि. कानि? मन्दारमाल्यानि. मन्दारं, मन्दारः इति सुरलोकस्य वृक्षः, पारिजातवृक्षः. तत्र मन्दाराणां नाम पारिजातपुष्पाणां माल्यानि, मालाः, केवलम् एकं पुष्पं न, बहूनि पुष्पाणि. पारिजातस्य एकं पुष्पमेव भूलोके दुर्लभं, कदाचिदेव लभ्यते. तत्र मन्दारकुसुमानां माल्यानि, एकस्यामेव मालायां बहूनि पुष्पाणि भवन्ति, तादृश्यः बह्व्यः मालाः, मन्दारमाल्यानि, तेषां मधुना, मधु नाम पुष्परसः, the nectar of the parijata flowers, tena pushparasena vasita, vasita nama surabhikrita. So fragrance which is scented, ityarthaha vasita vasabhumihi nivasasthanam, arthat dasharathasya griham kopi pravishati chet atyantam uttamaha sugandhaha, kasya saha sugandhaha parijata pushpanam malaha. Tatra yada arthat युद्धे दानवानां पराजयः भवति, ततः विजयोत्सवः भवति किल स्वर्गे, तत्र सर्वे देवाः अत्यन्तं सन्तोषेण पारिजातमाल्यानि यच्छन्ति दशरथाय, दशरथः गृहमानीय स्थापयति. इदानीं वयं कञ्चित् कार्यक्रमं गच्छामः, तत्र बोके इत्यादि लभ्यते चेत् गृहमागत्य स्थापयामः किल, तथा दशरथः तानि पारिजातमाल्यानि आनीय स्वस्य भवने स्थापितवान्. तेन अत्यन्तं सुगन्धि भवति तस्य निवासस्थानम् अथवा गृहम् इत्यर्थः. वृन्दारकारि विजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः, कः अर्थः? तदेकं निदर्शनं दीयते, भूलोके अपि यः स्वर्गसुखम् अनुभवति इत्यर्थः. यत् अत्यन्तं दुर्लभं भूलोके,
स्वर्गे एव लभ्यते, तदेव अत्र बहु भूरि लभ्यते दशरथस्य गृहे इति कविः वदति. अवगतम्? सो दशरथ लिव्ड् इन् दट् सिटि काल्ड् अयोध्या. एण्ड् वाट् कैण्ड् आफ् अ किङ्ग् वास् दशरथ? हि वास् द वन् हू वास् शेर्ड् हाफ् अ थ्रोन् बै Indra, who is the king of gods, that is, who was respected even by Indra. And also Vasabhumihi, his house or his residence was full of the fragrance Vasita. Okay, it was scented by the nectar of the Parijata flowers, of the garlands of Parijata flowers. So how did he get those Parijata garlands? It was given to him by the devas, who were very happy when he helped them in defeating the asuras. Ityarthaha. So anmayaha suravanditena sankrandanena vihitasana samvibhagaha vrindarakari vijaye sura loka labdha mandara malya madhuvasita vasabhumihi dasharathaha tam avasat. ताम नाम अयोध्या नगरीम आवसत इत्यर्थः. माल्यम इति नपुंसकलिंगे, माला इति स्त्रीलिंगे, सो तस्यैव तद्धित प्रत्ययः माल्यम इति नपुंसकलिंगे भवति. सो पश्यामः अग्रे किं तात्पर्यम्. दशरथः नाम नृपश्रेष्ठः अयोध्या नगरीम अधिवसति स्म. सः दशरथः देवराजस्य इन्द्रस्य अपि माननीयः. इन्द्रेण स्वस्य सिंहासने अर्थभागः तस्मै दशरथाय दत्तः आसीत्. किञ्च दानवानां विजयोत्तरं स्वर्गलोकात् लब्धानां पारिजातमालानां सुगन्धेन तस्य दशरथस्य निवासः सुरभितः आसीत्. तादृशः दशरथः. तामावसद्दशरथः सुरवन्दितेन सङ्क्रन्दनेन विहितासनसंविभागः वृन्दारकारिविजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः. आवसत् आ इति उपसर्गः, वसनिवासे इति धातुः, तस्य लङ्लकारे प्रथमपुरुषे एकवचनम् अवसत्, अवसताम् अवसन् इति. ताम आवसत इत्यत्र व्याकरणविशेषः. किं वदामः सामान्यतः? अयोध्यायां वसति इति सप्तमी विभक्तेः प्रयोगः क्रियते अधिकरणं. सो चेन्नै नगर्यां वसति इत्यादि. किन्तु यदा वसधातोः पूर्वं एते उपसर्गाः भवन्ति, आ अधि उप, उप अनु अधि आ इति वस्तुतः चत्वारः उपसर्गाः, तदा कर्म संज्ञा भवति. सो इन्स्टेड् आफ् सप्तमी वि यूस् द्वितीया विभक्ति बिकास् द अधिकरण बिकम्स् कर्म. सो इफ् इट् इस् जस्ट् वसति वि से अयोध्यायां वसति, बट् इफ् इट् इस् प्रिसीडेड् बै दीस् उपसर्गास् अयोध्याम् आवसति, अयोध्याम् अधिवसति, अयोध्याम् उपवसति. हरिः वैकुण्ठम् अधिवसति, शिवः कैलासम् उपवसति. सो अयं व्याकरणविशेषः, विशिष्टं सूत्रमस्ति इत्यतः वसधातोः पूर्वम् उप अनु अधि आङ् इति चत्वारः उपसर्गाः सन्ति चेत् कर्मसंज्ञा भवति, तेन द्वितीया विभक्तिः. दट् इस् वै हि सेस् ताम् आवसत् एण्ड् नाट् तस्याम् आवसत्. So it should have been tasyam, in the city. He lived in the city ityeva arthaha. Arthaha sayeva. Dasharatha lived in Ayodhya ityeva arthaha. Kintu prayoge tam ayodhyam avasat iti bhavati, natu ayodhyayam avasat. So tam avasat. Dasharatha suravanditena, suraihi vanditaha, suravanditaha tena. तृतीया तत्पुरुषः. सङ्क्रन्दनेन, इन्द्रस्य बहूनि पर्यायपदानि सन्ति. देर् आर् ऐ थिङ्क् मोर् देन् 30 पर्यायपदस् इन् द अमरकोश. इन्द्रो मरुत्वान् मघवा बिडौजाः पाकशासनः वृद्धश्रवाः शुनासीरः पुरुहूतः पुरन्दरः जिष्णुः लेखर्षभः शक्रः शतमन्युः दिवस्पतिः
वास्तोष्पतिः सुरपतिः बलारातिः शचीपतिः जम्भभेदी हरिहयः स्वाराट् नमुचिसूदनः संक्रन्दनः दुश्चवनः तुराशाट् मेघवाहनः. बहूनि पर्यायपदानि सन्ति. सो संक्रन्दन इस् वन् आफ् द पर्यायपदर्स् आफ् इन्द्र इत्यर्थः. इन्द्रः इत्यर्थः संक्रन्दनेन विहितासनसंविभागः. आसनस्य संविभागः आसनसंविभागः षष्ठी तत्पुरुषः. विहितः आसनसंविभागः यस्य. सो टु हूम्, फार् हूम् द शेरिङ्ग् आर् स्प्लिटिङ्ग् आफ् द आसन वास् डन् इत्यर्थः. वृन्दारकारिविजये, वृन्दारकाणाम् अरयः वृन्दारकारयः, वृन्दारकारीणां विजयः तस्मिन् षष्ठी तत्पुरुषः. सो वृन्दारकशब्दः, वृन्दारका दैवतानि पुंसि वा देवताः स्त्रियां. सो वृन्दारकाः इति देवाः इत्यस्य पर्यायपदम्, एवं दैवतानि देवताः इति सर्वं पर्यायम्. रिपौ वैरि सपत्न अरि द्विषत् द्वेषण दुर्हृदः. रिपुः वैरी, सपत्नः अरिः, द्विषत् द्विषन् द्वेषणः दुर्हृत् इति शत्रोः पर्यायपदानि. सुवृन्दारकारिविजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः. सो अ लाङ्ग् समस्तपद, बट् इट् इस् वेरि ईज़ि. एस् ऐ सेड्, लाङ्ग् समासस् यु जस्ट् हेव् टु टेक् देम् टु बै टु, दट् इस् आल्, देर् इस् नो अदर् थिङ्ग्. अर्थः ज्ञायते. सुरलोकः, सुराणां लोकः सुरलोकः षष्ठी तत्पुरुषः. सुरलोके लब्धं, सुरलोकलब्धं. सो सुरलोकलब्धानि कानि? मन्दारमाल्यानि, मन्दाराणां माल्यानि मन्दारमाल्यानि. सुरलोकलब्धानि मन्दारमाल्यानि. सो कर्मधारय समास, दिस् इस् सो सुरलोकलब्धमन्दारमाल्यानां मधु षष्ठी तत्पुरुषः. सो सुरलोकलब्धमन्दारमाल्यमधुना वासिता, बिकास् वासिता गोस् वित् वासभूमिः, इट् इस् स्त्रीलिङ्ग. सो फ्राग्रेण्टेड् और् सेण्टेड् बै इत्यर्थः. सो तृतीया तत्पुरुष, सुरलोकलब्धमन्दारमाल्यमधुवासिता, वासस्य भूमिः वासभूमिः. सुरलोकलब्धमन्दारमाल्यमधुवासिता वासभूमिः यस्य सः. सो वि आर् नाट् टाकिङ्ग् अबौट् द प्लेस् देर्, वि आर् टाकिङ्ग् अबौट् दशरथ हूस् हौस् इस् सच्. अतः यस्य सः इति बहुव्रीहिः. सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः. वसन्ततिलकावृत्तं. सो द फस्ट् श्लोक, लक्ष्मीं तनोतु. सो दट् इस् आल्सो इन् द सेम् छन्दस्. वि हव् सीन् द लक्षण आल्रेडि. सो तामा वसद्दशरथः सुरवन्दितेन संक्रन्दनेन विहितासनसंविभागः. वृन्दारकारिविजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः. अग्रे गच्छामः. एनी क्वश्चन्स्? So after this we have a gadya. Athasmin anapatyataya duyamana manase putrartham kratum ashvamedham vidhatum mantribhis samam mantrayamane dasharathe sumantrah prahrishtamana maharshe rangadesha sangatavagraha nigraha shaundasya vibhandakasuno ravashyam rishishrangasya prasadat prabhavo bhavita kumaranam iti sanat kumaro diritam puravrittam asmai dasharathaya kathayamasa. So a single gadya which describes Dasharathasya putrabhava prayuktaha shokaha. So the sadness or the sorrow of Dasharatha because of lack of progeny. Sumantrena suchitaha upayascha atra kathyate. Okay. So parachedaha. Anybody wants to try? Yes.
जानकी भगिनी, यू हैव टू अनम्यूट योर सेल्फ बाई क्लिकिंग ऑन द माइक्रोफोन. नमस्ते भगिनी. नमस्ते. अस्मिन् अनपत्यतया दूयमानमानते पुत्रार्थं क्रतु अश्वमेधं विधातुं मन्त्रिभिः समं मन्त्रयमाने दशरथे सुमन्त्रः प्रहृष्टमनाः प्रहृष्टमनाः महर्षेः अङ्गदेश सङ्गतौ सङ्गत सङ्गत अवग्रह विग्रह विभाण्डकसूनोः अवश्यं विभाण्डसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रसादात् प्रभवो प्रभवः प्रभवः भविता कुमाराणाम् इति सनत्कुमार सनत्कुमार उदीरितम् सनत्कुमारोदीरितम् सनत्कुमार उदीरितम् पुरावृत्तम् अस्मै दशरथाय कथयामास. सम्यक्. सो अथ अस्मिन् अनपत्यतया. So this is a ngamudagama sandhihi. Asmin anapatyataya. So there are two nakaras here. Right? Asmin anapatyataya iti chedaha tatra madhye nakarasya agamaha bhavati. So there is one more nakara added and the sandhi is called ngamudagama sandhi. So asmin anapatyataya duyamana manase putrartham kratum ashvamedham vidhatum मन्त्रिभिः समं मन्त्रयमाणे दशरथे सुमन्त्रः प्रहृष्टमनाः. सो यदा सन्धिः भवति तदा लोपः, देर् इस् नो विसर्ग हर्ड्, बट् छेदे विसर्गः भवति. प्रहृष्टमनाः महर्षेः अङ्गदेशसङ्गत अवग्रहनिग्रहशौण्डस्य विभाण्डकसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रभवः भविता कुमाराणाम् इति सनत्कुमार उदीरितं पुरा वृत्तं राज्ञे दशरथाय कथयामास. अथ अनन्तरं. सो दशरथः वसति, कश्चित् कालः गच्छति, सः सुखेन वसति, किन्तु किञ्चित् कालानन्तरम् अस्मिन् दशरथे इति अन्वयः. अस्मिन् इत्यस्य दशरथे इत्यनेन अन्वयः. अस्मिन् दशरथे पुरा यथा उक्तं तादृशे कोसलनृपतौ अनपत्यतया अपत्यं न अपत्यम् अनपत्यं नाम सन्ततेः अभावः तेन अनपत्यतया सन्ततेः अभावेन बिकास् ही डिड् नाट् हाव् एनी सन्स् दूयमान मानसे दूयमानं परितप्यमानं एक्स्ट्रीम्ली सैड इट इज वेरी एजिटेटेड मानसं मनः दूयमानं मानसं यस्य सह दूयमानमानसः दशरथः. सो व्हेन दशरथ वाज एक्स्ट्रीम्ली सैड बिकॉज ऑफ द लैक ऑफ सन्स पुत्रार्थं संतति प्राप्तये फॉर बिगेटिंग चिल्ड्रन अश्वमेधम क्रतुम. सो अश्वमेध सम्यकम यज्ञम विधातुम कर्तुम. सो टू परफॉर्म अ यज्ञ कॉल्ड अश्वमेध मंत्रिभिः समम. सो तस्य अमात्याः भवन्ति तैः सह अमात्यैः सह मंत्रयमाणे. सो ही वाज डिस्कसिंग. He was very sad that he did not have children and therefore he was discussing with his ministers about performing an Ashwamedha Yajna for begetting children. Mantribhihi samam mantrayamane dasharathe ityatra anvayaha. So it is a sati saptami prayoga. So when Dasharatha, who was extremely sad, was discussing with his ministers about performing an Ashwamedha sacrifice for
begetting children. Tada Sumantrah. Sumantrah Dasharathasya Amatyeshu Anyatamah. So one among Dasharatha's ministers. So the Valmiki Ramayana gives a list of 8 of his ministers. Drishtihi, Jayantaha, Vijayaha and so on. So Sumantra was one among them. Dasharathasya Amatyeshu Anyatamah Sumantrah Prahrishtamanah. Prahrishtamanah Purvamapi Drishtam Ramaha Prahrishtamanah iti. Prahrishtam manaha yasya saha santushta chittaha kat asmai dasharathaya kathaya masa. So the vakya ends there. So sumantraha prahrishtamanaha asmai dasharathaya kathaya masa. Asmai dasharathaya kathaya masa. Kim kathaya masa? Sanat kumaro diritam puravrattam. Sanat kumarena udiritam kathitam. Sanat kumaraha iti maharshihi. Atyantam pujyaha brahmanaha manasaputraha sanakaha sanandanaha sanatkumaraha sanatsujataha iti chatvaraha brahmanaha manasaputraha maharshayaha atyantam pujaniyaha tena sanatkumara maharshina brahmanaha manasaputrena kathitam purvam kadachit brahmasabhayam kathitam puravrittam purvavrittantam Asmai Dasharathaya Kathayamasa Uvacha. So when Dasharatha was conducting a discussion about performing the Ashwamedha sacrifice, Sumantra tells him about an earlier some information which was told by Sanat Kumara earlier. So Kim Uktam Sanat Kumaro Diritam Puravrattam. So Kim Tat Purvavrattam. What was it that Sanat Kumara said? So that was what comes in between iti maharsher angadesha sangata avagraha nigraha shaundasya vibhandaka sunor avashyam rishya shringasya prasadat prabhavo bhavita kumaranam iti. So this is what Sanat Kumara had said. What had Sanat Kumara said? Maharshehe rishivaryasya kasya angadesha sangata avagraha nigraha shaundasya angadeshe Anga iti deshaha. It's very famous because of Karana, Angaraja Karana. But even at the time of the Ramayana, Angadesha was a very famous country. So tasmin Anga namaka rashtre sangataha nama praptaha kaha avagraha. So avagraha is a drought. Anavrishtihi, vrishti pratibandhaha. Due to some reason, there is no rain for a long time. That is called avagraha or drought. So, Angadesha Sangataha Avagraha. So, when there was drought in the Anga country, Tasya Nigrahe, in controlling or removing that drought, Tasya Nigrahe Nivartane Shaundasya Dakshasya, that is who was able to relieve the drought which was in the Anga country, Tadrishasya Maharshehe. Kaha tadrishaha maharshihi vibhandaka sunoho. Vibhandaka maharshehe putraha. The son of a sage called Vibhandaka. Rishya shringasya. Tasya nama Rishya shringaha. So a very famous sage who is known to bring rains. Okay. Shringagiri kshetram. Tasya vasasthanamasi iti kathayantyata eva tatra shringagirihi iti nama. Tatra samipe, shringeri samipe, rishya shringasya devalayaha api asti. So prasiddhaha shlokaha ekaha vidyate. Rishya shringaya munaye vibhandaka sutaya cha namashantadhipataye sadya sadvrishti hetave. So vrishtyartham asya shlokasya parayanam kriyate. So this shloka is chanted for rains. So he was the son of a sage called Vibhandaka, the husband of Shanta. Sadhyaha sadvrishti hetave. Sadhyaha immediately sadvrishti hetave, who brings good rains, as in adequate, neither more nor less. Because both ativrishti and anavrishti is very dangerous. So sadvrishti hetave. Tadrishaha rishyashringaha. Maharshehe Angadesha Sangata Avagraha Nigraha Shaundasya Vibhandaka Sunohu Rishya Shringasya Prasadat
अनुग्रहेण सो बै हिस् ग्रेस अवश्यम सो अवश्यम इज इन बिटवीन विभाण्डकसूनोर अवश्यम ऋष्यशृंगस्य सो अवश्यम निश्चयेन कुमाराणां प्रभवः सो कुमाराणां पुत्राणां उत्पत्तिः अथवा जन्म भविता भविष्यति इति सनत्कुमारोदीरितम् So Sanatkumara had said earlier that when Dasharatha did not have sons, by the grace of Rishyashringa, the son of Vibhandaka, and he who relieved the drought in the Anga country, so by his grace, definitely there will be the birth of sons. That is what Sanatkumara had said. Now Sumantra recounts this to Dasharatha to relieve him of his shoka. Shoka Nivaranartham Sumantraha Etat Kathayati. अवगतम् अथ अस्मिन् अनपत्यतया दूयमानमानसे पुत्रार्थं क्रतुम् अश्वमेधं विधातुं मन्त्रिभिः समं मन्त्रयमाणे दशरथे सुमन्त्रः प्रहृष्टमनाः महर्षेः अङ्गदेशसङ्गत अवग्रहनिग्रहशौण्डस्य विभाण्डकसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रभवो भविता कुमाराणाम् इति सनत्कुमारोदीरितं पुरावृत्तम् अस्मै दशरथाय कथयामास सो रामायणे अपि उच्यते तस्य चैवं प्रभावस्य धर्मज्ञस्य महात्मनः सुतार्थं तप्यमानस्य नासीद्वंशकरस्सुतः सो इन् बिट्वीन् द रामायण देर् इस् अ लाट् आफ् डिस्क्रिप्शन् आफ् अयोध्या आफ् दशरथ आफ् हिस् मिनिस्टर्स् आफ् हिस् किङ्ग्डम् अण्ड् सो आन् So then he says, Tasya cha evam prabhavasya dharmagnyasya mahatmanaha dasharathasya ityarthaha sutartham tapyamanasya he who was very anxious to beget sons nasi dvamshakaras sutaha tadeva tyochyate anapatyataya duyamanamanase dasharathe अनन्तरम् एतदपि उच्यते एतत् श्रुत्वा रहस्सूतो राजानमिदमब्रवीत् श्रूयतां तत् पुरावृत्तं पुराणे च मया श्रुतम् सो हि सेस् दिस् इन्सिडेण्ट् ऐ हेड् हर्ड् ड्यूरिङ्ग् सम् पुराणकथन ऋत्विग्भिरुपदिष्टोऽयम् उपदिष्टोऽयम् पुरावृत्तो मया श्रुतः सनत्कुमारो भगवान् पूर्वं कथितवान् स्वयम् इति बालकाण्डस्य नवमे सर्गे सुमन्त्रः दशरथं कथयति So then he recounts the whole thing. So that story is also quite long there. So Bhoja condenses it. Usually the Gadya is for condensing a lot of, the story matter. The Varnana you get in the Padya and story is condensed in the Gadya. Okay. So Atha Asmin Anapatyataya. So Na Apatyam Anapatyam. अनपत्यस्य भावः अनपत्यता तद्धितप्रत्ययः तल् इति प्रत्ययः तया अनपत्यतया स्त्रीलिङ्गः तृतीया विभक्तिः एकवचनम् दूयमानमानसे दूयमानं मानसं यस्य सः दूयमानमानसः तस्मिन् सप्तमी विभक्तिः एकवचनम् दून्य उपतापे इति धातोः शानच् प्रत्ययः दूयमानम् इत्यत्र पुत्रार्थं क्रतुम् अश्वमेधं विधातुं मन्त्रिभिः समम् सो समम् सह साकं सार्धं समम् इति चत्वारि अव्ययानि रैट् फोर् अव्ययस् आल् आफ् देम् मीन् वित् आर् अलाङ्ग् वित् सो एतैः योगे तृतीया विभक्तिः भवति विनो सह रामेण सह तस्मिन्नेव अर्थे साकं सार्धं समम् सो हियर् समम् डस् नाट् मीन् ईक्वल् टु तस्मिन्नपि अर्थे समशब्दः अस्ति तेन समः इत्यादि अत्र तु वित् देम् इत्यर्थः मन्त्रिभिः समम् अमात्यैः सह इत्यर्थः सहयुक्ते अप्रधाने इति तृतीया विभक्तिः मन्त्रिभिः समम् मन्त्रयमाणे मत्रि गुप्तपरिभाषणे So the dhatu mantrayate, mantrana is discussing secretly. It's not an open discussion. So it's a secret discussion between a king and his ministers or with friends, etc. Gupta paribhashane iti dhatuhu, mantrayate, chatur dashamaganasya dhatuhu, shanach pratyayaha. So mantrayamane dasharathe,
पुल्लिंगे सप्तमी विभक्तौ एकवचनम्। अङ्गदेश संगत अवग्रह निग्रह शौण्डस्य इत्यस्ति। अवग्रहः वृष्टिर्वर्षं तद्विघाते अवग्राह अवग्रहौ समौ इत्यमरः। वृष्टिः वर्षं, सो इट मीन्स् रेन्स्, तद्विघाते, सो वेन् रेन्स् आर् प्रिवेण्टेड्, वेन् देर् आर् नो रेन्स्, इट् इस् काल्ड् अवग्राहः आर् अवग्रहः, बोत् वर्ड्स् आर् देर्। ओके, सो विभाण्डकसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रभवः भविता। भूसत्तायां धातोः लुट् लकारः, सो देर् आर् टू लकारस् फार् भविष्यत् काल। वन् इस् द कामन् लिट् भविष्यति पठिष्यति एट्सेट्रा, द अदर् इस् काल्ड् लुट् अनद्यतने भविष्यति, सो भविष्यत् काल विच् इस् नाट् टुडे, दट् इस् टुमारो आर् लेटर्। Okay, so such bhavishyatkala is given by lut. Bhavita, bhavishyati ityeva arthaha. Lut lakare prathama purushe ekavachanam. Bhavita, bhavitarau, bhavitaraha. Bhavitasi, bhavitasthaha, bhavitastha. Bhavitasmi, bhavitasvaha, bhavitasmaha. Iti rupani. So bhavita kumaranam iti sanat kumarena udiritam, sanat kumaro udiritam. पुरावृत्तम् अस्मै दशरथाय कथयामास। सो कथ वाक्यप्रबन्धे, सो कथ इस् टु नेरेट्, यु नो, इट् टु टेल् अ लाङ्ग् थिङ्ग्, इट्स् नाट् जस्ट् सेयिङ्ग् संथिङ्ग्, सो अ लाङ्ग् थिङ्ग् वाक्यप्रबन्धे, सो ग्रूप् आफ् वर्ड्स् और् ग्रूप् आफ् सेण्टेन्सस् इस् काल्ड् कथ, कथयति। सो लिट्लकारे प्रथमपुरुषे एकवचनं कथयामास। So, I have not given detailed samasa for all. If you have any doubts, you can ask anytime. Okay. So, atha asmin anapatyataya duyamana manase putrartham kratum ashvamedham vidhatum mantribhihi samam mantrayamane dasharathe sumantraha prahrishtamanaha maharshehe angadesha sangata avagraha nigraha shaundasya विभाण्डकसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रभवः भविता कुमाराणाम् इति सनत्कुमारोदीरितं पुरावृत्तम् अस्मै दशरथाय कथयामास। सो सुमन्त्रा नेरेट्स् एन् अर्लियर् इन्सिडेण्ट् विच् वास् टोल्ड् बै सनत्कुमार। वाट् वास् दट्? इट् वास् दट् दशरथ वुड् सर्टेन्ली बिगेट् सन्स् बै द ग्रेस् आफ् द सेज् ऋष्यशृङ्ग, the son of Vibhandaka, who succeeded in relieving the drought in the Angadesha. So this was told to Dasharatha by Sumantra when Dasharatha was discussing among his ministers to perform an Ashwamedha Yajna for getting sons. Agre gachhamaha. Any questions? अस्तु, अग्रिमं गद्यम् अस्ति। सोऽपि सुमन्त्रवचनाच्छान्ताधिः शान्ताकुटुम्बिनं सम्बन्धिनं मुनिमानीय वसिष्ठादिष्टम् अश्वमेधाध्वरं सरयूरोधसि विधाय तत्र पुत्रीयामिष्टिं विधिवत् कर्तुमारभत। सो दशरथ ब्रिङ्ग्स् ऋष्यशृङ्ग एण्ड् स्टार्ट्स् टु पर्फार्म् द यज्ञ देर्। ओके, सो परच्छेदं कोऽपि विवक्षति? कामाक्षी, न श्रूयते? अनेबल् टु हियर् यु, इस् योर् मैक्रोफोन् आन् आर् टर्न्ड् आन्? न श्रूयते। सो प्लीज़् टेक् इट्, यूजुवलि अ प्राब्लम् वित् द मैक्रोफोन् इफ् वि आर् एबल् टु, अनेबल् टु हियर् यु। सुधा महोदय,
सः अपि सुमन्त्रवचनात् शान्त आदिः शान्ताकुटुम्बिनं सम्बन्धिनं मुनिम् आनीय वसिष्ठात् इष्टम् अश्वमेधम् वसिष्ठ आदिष्टम् अश्वमेध अध्वरं सरयू रोदसी विधाय तत्र पुत्रीयं पुत्रीयां इष्टिं विधिवत् कर्तुम् आरभत. सम्यक्. सो सो ऋष्यशृङ्गम् अङ्गदेशात् आनीय दशरथः अश्वमेधयज्ञं पुत्रकामेष्टिं च आचरति. ओके, सो दिस् इस् अ वेरि कण्डेन्स् थिङ्ग् आफ् द स्टोरि, बिकास् द रामायण हेस् मेनी सर्गास् विच् डिस्क्रैब्स् ऋष्यशृङ्ग हौ हि वास् इन् अ फारेस्ट् वित् यु नो नो काण्टाक्ट् वित् पीपल्. विभाण्डक कीप्स् हिस् सन् in a forest without allowing him to meet anybody at all. So Romapada sends some Ganika stris to bring him, to lure him to Angadesha, and then he gives his daughter Shanta to him in marriage. So all that is not there in the Bhojaramayana. So Dasharatha simply goes, brings Rishyashringa and performs the sacrifice, both Ashwamedha and Putrakameshti. सो सः अपि सुमन्त्रवचनात् शान्ताधिः. सो सुमन्त्रवचनात् शान्ताधिः छत्वसन्धि, द तकार एण्ड् शकार कम् टुगेदर् यु गेट् द छकार देर्, सो दट् इस् काल्ड् छत्वसन्धि. शान्त आधिः शान्ता कुटुम्बिनं सम्बन्धिनं मुनिम् आनीय वसिष्ठ आदिष्टम् अश्वमेध अध्वरम् सरयूरोधसि विधाय तत्र पुत्रीयाम् इष्टिं विधिवत् कर्तुम् आरभत. सो सः अपि दशरथः अपि सुमन्त्रवचनात् सुमन्त्रेण कथितात् सनत्कुमारप्रसङ्गात्, सो बै द वर्ड्स् आफ् सुमन्त्र, शान्ताधिः शान्तः शमङ्गतः, सो काम्ड् आधिः, सो आधि व्याधि. So vyadhi is a physical ailment, adhi is a mental affliction. Okay? So adhihi nama manasika vyatha. Sumantrasya vachanam shrutva mama putraha bhavanti iti vishvasaha dasharathe utpadyate. Ataha tasya vyatha shanta. Astu yajnyam kurmaha nischayena putraha bhavanti iti santushtaha shanta adhihi. Shantaha adhihi nama manasika vyatha yasya tadrishaha. शान्ता कुटुम्बिनम्, शान्ता नाम रोमपादस्य पुत्री, अङ्गदेशस्य राजा रोमपादः तस्य पुत्री शान्ता, तस्याः पतिः, शान्ता कुटुम्बी नाम शान्तायाः पतिः ऋष्यशृङ्गः. सम्बन्धिनम्, सो देर् इस् ए डौट् हियर् आन् हौ टु इण्टर्प्रिट् दिस्. सो द व्याख्याकार हि इण्टर्प्रिट्स् एस् हि इस् द Jamata, that is the son-in-law of Romapada, who was like a brother to Dasharatha. Dasharatha and Romapada were very good friends, and since a friend's son-in-law, so he is as good as a relative. So there is also a story which says Shanta was actually Dasharatha's daughter who was given to Romapada in given as Dattakam. So she was adopted by Romapada. And therefore, Rishyashringa is a son-in-law of Dasharatha himself, because Shanta was originally his daughter. Sapi katha asti. So, Mula Ramayane sakshan na kathyate. So, there is nothing directly about this in the Mula Ramayana. But there also you have the word sambandhi. He is a relative. So, how is Rishyashringa a relative to Dasharatha? So, either, if we go by that story, it is a direct son-in-law. Or else he is the son-in-law of a friend, a very close friend. So, sambandhinam munim nama rishyashringam aniya. So, swayam dasharathaha gachati gatva sagauravam aryodhyam anayati rishyashringam shantamcha. So, ubhavapi anayati, dampati anayati. So, aniya vasishtha dishtam, vasishtha kulaguruhu
तेन आदिष्टम्। सो वसिष्ठः उक्तवान् अश्वमेधयज्ञं कुरु इति, अतः तेन आदिष्टम् अश्वमेधाध्वरम्। अध्वरः नाम यज्ञः, अश्वमेधनामकं यज्ञं सरयू रोधसि, सरयूनद्याः तीरे, रोधः नाम तीरम्। सो आन् द बेङ्क्स् आफ् द सररयू रिवर् विधाय कृत्वा, तत्र नाम तत्रैव सरयूतीरे एव, पुत्रीयाम् इष्टिम्। सो पुत्रकामेष्टिः, ये पुत्रान् कामयन्ते तैः क्रियमाणा वृष्टिः। सो पुत्रोत्पादनहेतुः यागः, सो अ याग विच् हूस् फल इस् टु प्रोवैड् सन्स्। सो पुत्रीयाम् इष्टिं विधिवत् यथाशास्त्रं कर्तुं विधातुम् आरभत उपाक्रमत। सो दशरथ whose agitation was eased by the words of Sumantra, so he brings Rishyashringa, the husband of Shanta, and on the banks of the Sarayu river, he first performs the Ashwamedha Yajna, which was ordered by his Kulaguru, and then he also starts to perform the Putrakameshti, which was suggested by Rishyashringa himself. So tatra balakande उच्यते, आदौ सुमन्त्रस्य वचः श्रुत्वा हृष्टो दशरथोऽभवत्, अनुमान्य वसिष्ठञ्च सूतवाक्यं निशाम्य च सान्तःपुरः सहामात्यः प्रययौ यत्र सद्विजः। सो टेकिङ्ग् वसिष्ठस् पर्मिशन्, हिमसेल्फ् गोस् अलाङ्ग् वित् हिस् वैव्स्, अलाङ्ग् वित् द मिनिस्टर्स्, हि गोस् टु ब्रिङ्ग् ऋष्यशृङ्ग फ्रम् अङ्गदेश। And then Rishyashringa says, Ishtim teham karishyami putriyam putrakaranat atharvashirasi proktaihi mantraihi siddham vidhanatah. Iti Rishyashringa swayam kathayati dashratham. Ashwamedha yajnam karayitva sahavadati astu idanim putrakameshtim karayami. Ishtim teham karishyami putriyam putrakaranat. Iti Rishyashringa dashratham kathayati. Evam पुत्रीयामिष्टिं कर्तुम् आरभते दशरथः। ओके, सो अर्थः अवगतः। शान्ताधिः, शान्तः आधिः यस्य सः, इकारान्तः पुल्लिङ्गः प्रथमाविभक्तौ एकवचनं, पुंस्याधिः मानसी व्यथा इति अमरः। सो आधि व्याधि, दे आर् पुल्लिङ्ग वर्ड्स्। सो कामन्लि वि टेन् टु थिङ्क् देम् एस् स्त्रीलिङ्ग वर्ड्स् लैक् बुद्धि सिद्धि एट्सेट्रा, but adhihi vyadhihi, both of them are pullinga words. Okay, so shantadhihi, shanta kutumbinam, kutumbah asya asti iti kutumbi, kutumba shabdat in pratyayah taddhitah gunin shabdavat kutumbin nakarantah, shantayah kutumbi, shanta kutumbi. So nakarantah pullingah द्वितीया विभक्तौ एकवचनं, शान्ता कुटुम्बिनं सम्बन्धिनं। सो सम्बन्धः अस्य अस्ति इति सम्बन्धिन्, सो वेरि सिमिलर् वर्ड्स्, तत्रापि इन् प्रत्ययः, नकारान्तः पुल्लिङ्गः, द्वितीया विभक्तौ एकवचनं, सम्बन्धिनं। मुनिम् आनीय वसिष्ठादिष्टं, वसिष्ठेन आदिष्टः तम् अश्वमेधाध्वरम्, अश्वमेधः इति अध्वरः। सो कर्मधारय समासः, तं यज्ञः सवोद्धरो यागः, यज्ञः सवः अध्वरः यागः, दे आर् आल् पर्यायपदस्। सरयू रोधसि, सरैवाः रोधः तस्मिन्, रोधस् इति सकारान्तः नपुंसकलिङ्गः सप्तमी विभक्तौ एकवचनं, कूलं रोधश्च तीरं च। सो यु हाव् कूलं, रोधः, तीरम्, all these are words for the bank of a river. Putriyam, putranam yam putriya, so putra shabdat ch iti taddhita pratyayah. You have tvadiya, madiya, so all these are similar words with the ch pratyaya. Mama idam madiyam, tava idam tvadiyam, putrasya idam putriyam ityadi. Ishtim विधिवत् कर्तुम् आरभत, आ उपसर्गः रभराभस्ये इति धातुः, रभते लङ्लकारे प्रथमपुरुषे एकवचनम् आरभत।
Okay. So that's it for today. So adya asti prashasta janalochananam ananda sandayishu kosaleshu ajnya samutsarita danavanam rajyam ayodhyeti puriraghunam iti ayodhya nagaryaha varnanam drishtam tama vasad dasharathas suravanditena sankrandanena vihitasana samvibhagaha ವೃಂದಾರಕಾರಿ ವಿಜಯೇ ಸುರಲೋಕಲಬ್ಧ ಮಂದಾರ ಮಾಲ್ಯ ಮಧುವಾಸಿತ ವಾಸ ಭೂಮಿಃ ದಶರಥಸ್ಯ ವರ್ಣನಂ ಇಂದ್ರೇಣೈವ ದತ್ತಾರ್ಧಾಸನಃ ಸ್ವರ್ಗಸುಖಂ ಅನುಭವನ್ ರಾಜಾ ದಶರಥಃ ಅಯೋಧ್ಯಾನಗರ್ಯಾಂ ವಸತಿ ಸ್ಮ ಅಥಾಸ್ಮಿನ್ ಅನಪತ್ಯತಯಾ ದೂಯಮಾನ ಮಾನಸೇ ಪುತ್ರಾರ್ಥಂ ಕ್ರತುಮಶ್ವಮೇಧಂ ವಿಧಾತುಂ ಮಂತ್ರಿಭಿಃ ಸಮಂ ಮಂತ್ರಯಮಾಣೇ ದಶರಥೇ ಸುಮಂತ್ರಃ ಪ್ರಹೃಷ್ಟಮನಃ ಮಹರ್ಷೇ ರಂಗದೇಶ ಸಂಗತ ಅವಗ್ರಹ ನಿಗ್ರಹ ಶೌಂಡಸ್ಯ ವಿಭಾಂಡಕ ಸೂನೋರವಶ್ಯಂ ಋಷ್ಯಶೃಂಗಸ್ಯ ಪ್ರಸಾದಾತ್ ಪ್ರಭವೋ ಭವಿತಾ ಕುಮಾರಾಣಾಮಿತಿ ಸನತ್ಕುಮಾರೋದೀರಿತಂ ಪುರಾವೃತ್ತಂ ಅಸ್ಮೈ ದಶರಥಾಯ ಕಥಯಾಮಾಸ. ಸೊ ಸುಮಂತ್ರ ಟೆಲ್ಸ್ ಹಿಮ್, ಸೊ ದಶರಥ ಇಸ್ ವೆರಿ ಸ್ಯಾಡ್ ಫಾರ್ ಸನ್ಸ್. ಪುತ್ರಶೋಕಾತ್ ಪುತ್ರಾಃ ನ ಸಂತಿ ಇತಿ ಶೋಕೇನ ಖಿನ್ನಃ ಸಹ ಅಶ್ವಮೇಧಯಜ್ಞಂ ಕರ್ತುಂ ಅಮಾತ್ಯೈಃ ಸಹ ಚರ್ಚಾಂ ಕರೋತಿ. ತದಾ ಸುಮಂತ್ರಃ ಕಥಯತಿ ಬ್ರಹ್ಮಣಃ ಮಾನಸಪುತ್ರೇಣ ಸನತ್ಕುಮಾರೇಣ ಏವಂ ಕಥಿತಂ ವಿಭಾಂಡಕಪುತ್ರಸ್ಯ ಋಷ್ಯಶೃಂಗಸ್ಯ ಪ್ರಸಾದಾತ್ ನಿಶ್ಚಯೇನ ಪುತ್ರೋತ್ಪತ್ತಿಃ ಭವಿಷ್ಯತಿ ಇತಿ. ಸೋಪಿ ಸುಮಂತ್ರವಚನಾಚ್ಛಾಂತಾಧಿಃ ಶಾಂತಾಕುಟುಂಬಿನಂ ಸಂಬಂಧಿನಂ ಮುನಿಮಾನೀಯ ವಸಿಷ್ಠಾದಿಷ್ಟಮಶ್ವಮೇಧಾಧ್ವರಂ ಸರಯೂರೋಧಸಿ ವಿಧಾಯ ತತ್ರ ಪುತ್ರೀಯಾಮಿಷ್ಟಿಂ ವಿಧಿವತ್ ಕರ್ತುಂ ಆರಭತ. ಸೊ ದಶರಥಃ ಸ್ವಯಂ ಗತ್ವಾ ಋಷ್ಯಶೃಂಗಂ ಆನಯತಿ, ತಸ್ಯ ಯಾಜಕತ್ವೇ ಅಶ್ವಮೇಧಯಜ್ಞಂ ತಥಾ ಪುತ್ರೀಯಾಂ ಇಷ್ಟಿಂ ಚ ಸರಯೂನದ್ಯಾಃ ತೀರೆ ಕರೋತಿ. ಇತ್ಯತ್ರ ಸ್ಥಗಯಾಮಃ. ಅಗ್ರಿಮವರ್ಗೇ ಅಗ್ರೇ ಪಶ್ಯಾಮಃ. ಎನಿ ಕ್ವೆಶ್ಚನ್ಸ್? ಲಕ್ಷ್ಮೀನ್ ತನೋತು ನಿತರಾಮಿತರಾನಪೇಕ್ಷಮಂಘ್ರಿದ್ವಯನ್ ನಿಗಮ ಶಾಖಿ ಶಿಖಾ ಪ್ರವಾಲಂ ಹೈರಂಬಮಂಬುರುಹಡಂಬರಚೌರ್ಯ ನಿಘ್ನಂ ವಿಘ್ನಾದ್ರಿಭೇದ ಶತಧಾರಧುರಂಧರಂ ನಃ.